ओं श्री हरये नमः। अथ श्रीमन्नारायणीये एकोनशीतितमं दशकं रुक्मिणीहरणं वर्णनम्। बलसमेतबलानुगतो भवान् पुरमगाहत भीष्मकमानितः द्विजसुतं त्वदुपागमवादिनं धृतरसातरसा प्रणनाम सा भुवनकान्तमवेक्ष्य भवद्वपुः नृपसुतस्य निशम्य च चेष्टितं विपुलखेदजुषां पुरवासिनां सरुदितैरुदितैरगमन्निशा तदनुवन्दितुम् इन्दुमुखी शिवां विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृता कुलवधूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य च सादरं मुहुरयाचत तत्पदपङ्कजे निपतिता पतितां तव केवलं समवलोककुतूहलसङ्कुले नृपकुले निभृतं त्वयि च स्थिते नृपसुता निरगाद्गिरिजालयात् सुरुचिरं रुचिरञ्जितदिङ्मुखा भुवनमोहनरूपरुचा तदा विवशिताखिलराजकदम्बया त्वमपि देव कटाक्षविमोक्षणैः प्रमदया मदयाञ्च कृशे मनाक् क्वनु गमिष्यसि चन्द्रमुखीति तां सरसमेत्य करेण हरन् क्षणात् समधिरोप्य रथं त्वमपाहृताः भुवि ततो विततो निनदो द्विषां क्वनु गतः पशुपाल इति क्रुधा कृतरणाय दुभिश्च जिता नृपाः न तु भवानुदचाल्यत तैरहो पिशुनकैशुनकैरिव केसरी तदनु रुक्मिणमागतमाहवे वधमुपेक्ष निबध्य विरूपयन् हृतमदं परिमुच्य बलोक्तिभिः पुरमया रमया सह कान्तया नवसमागमलज्जितमानसां प्रणयकौतुकजृम्भितमन्मथाम् अरमयः खलु नाथ यथा सुखं रहसितां हसितां शूलसन्मुखीं विविधनर्मभिरेव महर्निशं प्रमदमाकलयन् पुनरेकदा ऋजुमतेः किल वक्रगिरा भवान् वरतनोरतनोदतिलोलतां तदधिकैरथलालनकौशलैः प्रणयिनीमधिकं सुखयन्निमाम् अयि मुकुन्द भवच्चरितानि नः प्रगदतां गदतान्तिमपाकुरु। ओं श्री हरये नमः। अथ श्रीमन्नारायणीये एकोनशीतितमं दशकं समाप्तम्।